इदानीं वयं विशेषान् सामान्यान् च नियमान् समास विषये किञ्चित् पठामः। केचन विशेष नियमः वर्तन्ते, केचन सामान्य नियमः वर्तन्ते समासगतः। तत्र सामान्य नियमः आदौ स्मरणीयः। संधिकार्यं समासे संधिकार्यं अवश्यं कर्तव्यं भवति। यथा भगवतः अनुग्रहः भगवद् अनुग्रहः किं भविष्यति? भगवद् अनुग्रह भगवतः अनुग्रह भगवद् अनुग्रह तो संधि प्राप्त वर्तते। जश जस्व संधि अस्तर भविष्यति। नकारस्य लोपः भवति, नकार लोपः अवश्यं करणीयः वर्तते। यथा राज्ञः पुरुषः राजपुरुषः, राज्ञः पुरुषः राजपुरुषः, नकारस्य कथं लोपः भवति? अवश्यं लोपः भवति। राजनगस् पुरुषसु नकारस्य लोपः भविष्यति, तो तदा रूपं किं सेत्स्यति? राजपुरुषः। सामान्य नियमे वर्तते नयात् लोपः, न धर्मः न नकारस्य लोपः भवति, तदा किं सेत्स्यति? अधर्मः अधर्मः। एवमेव नुडागमः भवति, न उत्तमः अनुत्तमः, नुडागमः जातः वर्तते अनुत्तमः। एवमेव न ईश्वरः अनीश्वरः, न ईश्वरः अनीश्वरः। इमे चत्वारः सामान्यनियमाः वर्तन्ते। एवमेव केचन नियमाः कीदृशाः वर्तन्ते? विशेषनियमाः वर्तन्ते। तत्र अस्ति कुम्भदभावः, महतः आत्वम्, आनं दीर्घः इति एते नियमाः वर्तन्ते। यथा दीर्घारज्जुः कुम्भदभावः भविष्यति, तो किं भविष्यति? दीर्घरज्जुः किं भविष्यति? दीर्घरज्जुः। स्थिता प्रज्ञा यस्य सः किं भविष्यति? स्थितप्रज्ञः किं भविष्यति? स्थितप्रज्ञः। महतः आत्वम्, आत्वं भवति, आत्वम् अपि भविष्यति, तदा भवति महान् चासौ देवः किं भविष्यति? महादेवः। आत्वं भवति तदा महादेवः इति भवति। महती सेना महासेनः इति रूपं भविष्यति। आनं भवति विशेषनियमे, तो माता च पिता च माता पितरौ किं जातम्? माता पितरम्। आनं जातमस्ति तदा माता पितरौ, पिता पुत्रा पिता च पितुः, पुत्रा पिता च पुत्रश्च पिता पुत्रः इति रूपं भविष्यति, पिता पुत्रौ इति रूपं भविष्यति। परन्तु पितुः नाम इत्यत्र न भविष्यति, पितुः नाम इत्यत्र न भविष्यति, तदा किं भविष्यति? पितृनाम इति भविष्यति। दीर्घा अपि भवति क्वचित्, यथा मुष्टि मुष्टि मुष्ट्या मुष्ट्या प्रहृत्य इदं प्रवृत्तं युद्धं, तदा किं भविष्यति? मुष्टि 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 इति दीर्घत्वं भवति। तो एते विशेषनियमः वर्तन्ते। एवं कृत्वा समासे अस्माभिः एते नियमः क्रियः, तद्द्वारा अस्माभिः सन्धिकार्यं क्वचिदपि न त्यक्तव्यं यदि समासं कुर्मः। यदि सन्धिकार्यः कार्यम् अनिवार्यतया करणीयं भवति। एवं केचन सामान्यनियमः पूर्वपदम् आश्रित्य वर्तन्ते, एवमेव केचन नियमः उत्तरपदम् आश्रित्य वर्तन्ते। भवन्तः नियमितकक्षाम् आगच्छन्ति चेत् एतान् नियमान् एव अवगन्तुं शक्नुमः।